श्रीनीलसरस्वती स्तोत्रम्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धीश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधीः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनो भवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमये त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधीः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे, प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे, फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले, खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये। वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी, गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे, नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे, सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं। खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले, व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते, सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वयीमूर्धज, ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय। मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके, हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः। मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा, परावेदानां न हि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये। त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम्। तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः, संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान्, मातस्ते पदसेवने हि विमुखान् किं मन्दधीः सेवते। मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते, देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः। देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे, तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं। त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते, भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः, दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो, डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले। लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां, स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं। मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः। क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः। ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः, प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः। लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत्, लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान्। कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्,
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां न हि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम्। तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवे न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां न हि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम्। तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनो भवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमये त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां न हि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनो भवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधीः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनो भवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरी भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां न हि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधीः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवे न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं चादधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वयीमूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां न हि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम्। तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवे न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीगणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रिकपालोत्पले खड्गं च दधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धेश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धने कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रस्त्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वये मूर्धज ग्रन्थिश्रेणिनिर्मुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना विन्द्वर्धचन्द्राम्बिके हुंफट्कारमये त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननि त्रिधामघटिता स्थूलातिसूक्ष्मा परावेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतां तथा शशिरवि न संव्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखाः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटास्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनो भवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद्भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान् यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत्
विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमापुनुयात्। श्रीबृहन्नीलतन्त्रे तारास्तोत्रम् अथवा श्रीनीलसरस्वतीस्तोत्रं सम्पूर्णम्।